Come forward. Ishwarekum sarvabhivaradam alankaranam kurjana deepalakshmi. Om Devem Vajavadayanta Devastavahanadi Shodashopchar Pujam Samarpayami Yatra Yogeshwara Krishna Yatra Vahdodruddhara Tatra Sri Rujorbhute Dhruvane Dhrmadharmava Sudaya Sakala Kalyanam Bhajaram Yatrayamagi Devi Narayani Namaste Abhya Namaha Om Vamaheshwarabhya Namaha Vani Hiranyatmabhya Namaha Om Shashi Vandrabhya Namaha Om Arundhati Vasishtabhya Namaha Om Sri Sridharvandaya Namaha नारायण्यहं अस्तं प्रक्षालयहं केशवाय स्वाहं नारायणाय स्वाहं अस्तं प्रक्षालयः गोविन्दाय नमः हरिनामदेयस्य पुष्यमे नक्षत्रजाताय अस्य यजमान्यस्य धर्मवत्ये समेतस्य सुजातानामधेयस्य गुणासुतः मोक्षोदधारा सर्वे सप्तभीमा वसुन्धरा युक्वे जोतिर्वेदो सामवेदो धर्मना अंगेशसैधा सर्वे कलशां समासितः आयान्त कलशपूजार्थं दुर्दक्षेकारक गंगे जयमने चैव गोदावरी सौजलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा कृष्णवेणी च गौतमी भागीरथी विख्याता पञ्चगङ्गा प्रकीर्तिता आकलशेषुता आबोधोस्वरा ओम ओम शुद्ध जलाय विद्महे पाशः सुमुखो भव सुप्रसन्नो भव यजमान्यस्य अभिमुखो भव कलशोदकेन पूजा द्रव्यपदे सदा देवदास्रदारेण सर्वसदं विश्वक्सेनं तमाश्रे ओं गणानान्तवा गणपतिं नमामहे कविं कवीना उपमस्रवस्वदा आनश्रुणवन्नो दिवस्ये दसादं महागणाधिपते नमः शुक्लां भरतं विष्णुं शपर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे महागणाधिपते नमः स्वस्ति अमृतं वै प्राण पूजयामि स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं गुरो ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नखचित सिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि त्रीणि पदावचक्रमे चक्रमे त्रयधानदेवनं समूढमस्यभागं सुरे पादयोः पाद्यं समर्पयामि पवित्रं प्रजापतिर्यत्सहजं प्रस्तादो आयुष्यमग्रियं प्रथमं शुभ्रं यज्ञोपवीतं परमस्तं ईश्वरान्तरालक्षाक्षुष्टाङ्गरेशनीम् ईश्वरीं सर्वभूतानां तामेवोपक्वये श्रियं दिव्यश्री चन्द्रं समर्पयामि हरिद्राजचूर्णं समर्पयामि श्री महागणाधिपतये नमः नानाविध परिमलपत्र पुष्पे मूर्धानन्दिवारदं पृथिव्या वैश्वानरो कविगं सम्राजमासीनानागन्धे सुसंयतं भूमवाग्रामेव साकविरहाजं श्रीदेश्रेयाजनो गृहे लक्ष्मीराष्ट्रस्य मुखेदया मासकं श्रियां सेवानुवेगं श्रीजातवा पूर्णमहादेवोदियोदानन्दे एकदा ब्रह्मणमपहरते आयस्तेजो ददाते सम्राजं च विरहाजं श्रीदेवसिद्धिवनानिकां बोधरश्च विघ्ननाशनानिका शून्यादि विद्यारम्भे महायेजा प्रवेश निर्गमे सदा संग्रामे सर्वकार्येषु विघ्नस्तस्य निजायते विश्वक्सेनाय विद्महे वेत्रहस्ताय दिवे तन्नो शान्त प्रचोदयात् दिव्य सुवर्ण मंत्रपुष्पं समर्पयामि आत्मप्रदक्षिणे नमस्कारां समर्पयामि प्रणेर्या अफलापुष्प या फलने आपलः पुष्पायाश्च पुष्पिने बृहस्पति प्रसूतहस्तावो मुञ्चन्तगम्मसः फलं मनोहार्दफलं पुत्रभारङ्गकरसदृशमेकमलं शुभाङ्गं लक्ष्मीकान्तं कमलहेनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं गोत्सवोद्भासिताङ्गं लक्ष्मीं क्षीरसमुद्रराजतयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तमणितां लोकैकदीपाङ्कुरहं श्रीमन्वन्धकरः क्षलद्भवद्ब्रह्मेन्द्रगङ्गाधरां त्रैलोक्यगुण्मनें सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्नं सर्वदा पराङ्कुशोपाशमभीमुद्रां गणैर्वहन्ते कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां वदेहं वन्दां जगदीश्वरन्दाः सर्वमङ्गलमाङ्गल्ये शुभे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते श्रीभूनीलासमेतलर्मेरङ्गासन श्रीवेङ्कटेश्वरस्वामिनः ध्यायामि ध्यानं महालक्ष्मी महाकायै नमः शौर्ये नमः चक्रपाणे नमः जनार्दनाय नमः वासुदेवाय नमः भुवनेश्वराय नमः श्रीधराय नमः देवकी पुत्राय नमः पार्थसारथये नित्याय नमः
नित्यतृप्ताय नमो नित्यानन्दाय नमः सुराध्यक्षाय नमो निर्विकल्पाय नमः ब्रह्मधाय वेदवास्ये नमः गुहाश्रियाय वेदगर्भाय विभवे विष्णवे नमः श्रीमते नमो त्रैलोक्यभूषणाय नमः यज्ञमूर्ते नमः अमे नमः अनन्ताय नमः अनन्तविक्रमाय नमः मायाधाराय नमः निराधाराय नमः पूजाय नमः श्री भूनीलासमेत नमः सर्वदेवानां धूपोऽयं प्रतिगुह्यताम् चक्रवर्तिधनुजाय सार्वभौमाय मङ्गलम् अक्षुडु वेंकटेशाय मङ्गलम् मङ्गलं प्रभोजाय सार्वभौमाय मङ्गलम् मंगलाशासनमहापदाचार्य जातवेदो कामश्रं पुरुषेन्द्रनागे श्रियामातृयो विष्णोः परमं पदकं सदा पश्यन्तु सूर्यः दिवीव चक्षुरादिदन्तचक्राशो मन्यवो जाग्रवाग्ं सस्वमिद्धते विष्णोर्यत्परमं पदं पर्याप्यान्तराजाय सर्वस्योमोदरात्मौ उत्तमं महद्भवति सर्वस्याप्ये सर्वस्वधित्ये सर्वमेन्द्राप्नोति सर्वमे ओम धाता प्रस्ताजमदाजहाराय वै श्रवणाय महाराजाय नमः ओम स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पदे पदे पापोहं पापकर्माणां पापात्मा पापसम्भवः त्राहिमां कृपया देवा शरणादेवी शरणागतवत्सले अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो जनार्दन रक्षो परमेश्वर महालक्ष्मी महाकाली महासरस्वती देवता भक्तिहीनं मया हिरण्यप्राकारमार्तां दुरन्ते वृत्तां दर्शयन्ते पद्मे स्थितां पद्मबन्धां त्वामिहो भक्वये श्रियं चन्द्रां प्रभुवा तस्य बलानुतमसानुतमायान्तरायाश्च भाग्याः लक्ष्मीम् उपैतुमां देवी सखः कीर्तिश्च मैनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुद्दिञ्च ददातु मे शुक्तिपासाफलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमुद्धिञ्जः सर्वाङ्गनिर्नमे गृहात् गन्धद्वारान् दुराधुषा नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां त्वामिहो भक्वये श्रियं श्रीर्विश्रीदाम्यशः कर्तमेन प्रजा भूता महि सम्भव कर्तम श्रियं वासय मे कुले मातर्मध्वमालिनीम् आपसृजन्तु स्निग्धा आर्द्रां यकरणीं यष्टिन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यष्करणीं प्रजां हिरण्यं प्रबोधङ्गाबोधाश्रेष्वान् विन्दाद्यमन्वहं श्रियं वंशधरस्सुजा श्रीकामास्तु तुलधवेत् आनन्दगणतमसेवा चिक्लीदिविश्वाः रुचयस्वे स्वयं पुत्रा स्वयं श्रीदेवी देवतः पद्मासने पद्मोरुः पद्माक्षे पद्मसम्भवे अश्वधाये च गोधाये धनधाये महाधने धनं मे सुदां देवे सर्वकाम्यार्थसिद्धये पुत्रबहुप्रधनं धान्यं मत्स्यसम्पसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्तुते लक्ष्मी क्षीरसमुद्रराजनयां श्रीरङ्गधामेश्वरीं दासीभूतनमस्तुते नेत्राम्बदेहमम्बां जगदीश शान्तिः अध पुरुषो ह वै नारायणो कामयता ब्राह्मणो वै all the best. Sir, all the best. All the best. Mama, all the best. All the best. Vijay mana ఏమంటారు?
Ready, sir? Sound like a start camera. Okay, Ready, Vamshi? Announcement. Sri Venkateshwara Creations, production number 34, Murthum shot. All the best to Sherva, Samantha and the whole team. కొంచెం కిందకి ఇటండి సార్ ఒకసారి ఆయన అలాగే అంటారు ఓకే ఒక్క నిమిషం సార్ థ్యాంక్ యూ ఎవ్రీవన్ నన్ను కూడా సడన్ గా లంచ్కి వచ్చాను ఓకే సార్ క్యారెక్టర్ అలవాటు చేస్తాను ఓకే యాండి ఇట్లా తీసుకున్నాను